निःशसि सूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषम् दिशो पुण्यो गन्धः पृथिव्याम् च तेजश्चास्मि विभावसौ जीवनम् सर्वभूतेषु तपश्चास्मि तपस्विषु बीजम् माम् सर्वभूतानाम् विद्धि पार्थस्तनातनम् बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलम् बलवताम् चाहम् कामरागविवर्जितम् धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहम् तेषु ते मये त्रिभिर्गुणमयैर्भावै रेभिः सर्वमिदम् जगत् मोहितम् नाभिजानाते मामेभ्यः परमव्ययम् देवेभ्ये सा गुणमये मम माया दुरत्यया मामेव ये प्रपद्यन्ते माया मेताम् तरन्ति ते न माम् दुष्कृति नो मूढा प्रपद्यन्ते नराधमाः मयया पहृतज्ञाना आसुरम् भवमाश्रिताः चतुर्विदा भजन्ते माम् जना सुकृतिनोऽर्जुना आर्तो जिज्ञासुरर्थार्थे ज्ञाने च भरतर्षभ तेषाम् ज्ञाने नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थ अहम् सच्च मम प्रिया उदारा सर्व एवैते ज्ञाने त्वात्मैव मे मतम् अस्थितः स हि युक्तात्मा मामेवानुत्तमाम् गतिम् बहूनाम् जन्मनामन्ते ज्ञानवान् माम् प्रपद्यते वासुदेवः सर्वमिते स महात्मा स दुर्लभः कामैस्तैस्तैर्हितज्ञानाः प्रपद्यन्तेऽन्यदेवताः तम् तम् नियममास्थाय प्रकृत्या नियता स्वया यो यो याम् याम् तनुम् भक्तः श्रद्धयार्चितुमिच्छते तस्य तस्याचलाम् श्रद्धाम् तामेव विदधाम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्त्वफलम् तेषाम् तद्भवत्यल्पमेधसाम् देवान् देवयजो यान्ते मद्भक्त्या यान्ति मामपि अव्यक्तम् व्यक्तिमापन्नम् मन्यन्ते माम बुद्धयः परम् भावमजानन्तो ममाव्ययमनुत्तमम् नाहम् प्रकाशः सर्वस्य योगमाया समाप्रितः मूढोऽयम् नाभिजानाते लोको मामजमव्ययम् वेदाहम् समते तानि वर्तमानानि चार्जुन भविष्याणि च भूतानि माम् तु वेद न कश्चन इच्छा द्वेषः समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहम् सर्गे ज्ञान्ति परन्तप येषाम् त्वन्तगतम् पापम् जनानाम् पुण्यकर्मणाम् ते द्वन्द्वमोहनिर्मुक्ता भजन्ते माम् दृढा व्रताः जरा मरण मोक्षाय मामाश्रित्य यतन्ति ते ब्रह्म तद्विदो कृत्स्न मध्यात्मम् कर्म चाखिलम् साधि भूतादि दैवम् माम् साधि यज्ञम् च ये विदुः प्रयाणकालेऽपि च माम् ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमो अध्यायः श्रीनारायणार्पणमस्तु हरेः ॐ। अथ अक्षर ब्रह्म योग नामको अष्टमो अध्यायः आरभ्यते। अर्जुन उवाच किम् तद् ब्रह्म किमध्यात्मम् किम् कर्म पुरुषोत्तम
अधिभूतं च किं प्रोक्तं अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाण काले च कथं ज्ञेयोऽस्ति नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्ग कर्म सञ्जितः अधिभूतं क्षरो भाव पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृताम्बर अन्तकाले च मामेवं स्मरन् मुक्त्वा कलेबरम् यः प्रयाति स मद्भावम् याति नास्त्यत्र संशयः यम् यम् वापि स्मरम् भावम् त्यजन्ते कलेबरम् तं तमेवेति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पित मनोबुद्धिः मामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितार मणोरणीयांस्मनरुस्मरित्यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसा चलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सत्तं परं पुरुषमुपैहि दिव्यम् यदक्षरं वेदविदो वदन्ते विशन्ति यद्यतयो वेतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ते तत्ते पदं सङ्ग्रहेण प्रवक्षे सर्वद्वाराणि संयम्य मनोहृति निरुध्य च मूर्ध्या धायात्मनः प्राणम् आस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहम् स याति परमां गतिम् अन्नन्यचेता सततम् यो मां स्मरति नित्यशः तस्याहं सुलभ पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयं शाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्म भवनात् लोकाः पुनरावर्तितोऽर्जुनः मामुपेत्य तु कौन्तेय्य पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्ताम् तेहो रात्रविदौ जनाः अव्यक्ताद्व्यक्तयः सर्वा प्रभवन्त्यः रागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामः स एवायम् भूत्वा भूत्वा प्रलीयते रात्र्यागमे वस पार्थ प्रभवत्यः रागमे परस्तस्माद् भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यते अव्यक्तोऽक्षर इत्युक्ता तवाहो परमां गतिम् यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परपार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थाने भूताने येन सर्वमिदं ततम् यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालम् वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ते ब्रह्म ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायणम् तत्र चान्द्रमसं ज्योतिर्योगे प्राप्य निवर्तते शुक्लकृष्णे गतिह्येते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुते पार्थ जानन् योगे मुह्यते कश्चन तस्मात् सर्वेषु कालेषु
योग युक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगे परं स्थानमुपेति चाद्यम्। ओम तत्सदिते श्रीमद् भगवत गीता सूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्म योगो नाम अष्टमोऽध्यायः। श्रीनारायणार्पणमस्तु। हरेः ओम। अथ राज विद्या राजगुह्य योग नामको नवमो अध्यायः आरभ्यते। श्री भगवानुवाच इदं तु ते गुह्यतमं प्रवक्षाम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे सुभात। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्दधाना पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसार वर्त्मने। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मस्तानि सर्वभूतानि न चाहं तेष्वस्थितः न च मस्तानि भूतानि पश्चमे योगमेश्वरं। भूतभिन्न च भूतस्थो ममात्मा भूत भावनः। यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मस्तानित्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्ताने कल्पादो दृश्याम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवशं प्रकृतेर्वशात्। न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। उदासेनवदासेनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्वित्परिवर्तते। अवजानन्ति मां मूढा मानसिं तनुमाश्रितम्। परं भावम् अजानन्तो मम भूतमहेश्वरम्। मोघाशा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः। भजन्त्यन्यमनसो ज्ञात्वा भूतातिमव्ययम्। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते। एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्। अहं क्रतुरहं यज्ञः स्वदाहं महमौषधम्। मन्त्रोऽहं महमेवाज्यम् अहमग्निरहं हुतम्। पितामहस्य जगतो माता धाता पितामह। वेद्यं पवित्रमुङ्कार ऋक्साम यजुरेव च। गतिर्भर्ता प्रभु साक्षी निवास शरणं सुहित। प्रभव प्रलय स्थानं निधानं बीजमव्ययम्। तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च। अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन। त्रैविद्या मां सोम पापो तपाप यज्ञैरिष्ट्वा स्वर्गं ते प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोक मस्नन्ति दिव्यान् दिवि देव भोगान्। ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति। एवं त्रहि धर्ममनुप्रपन्ना गतागतं काम कामा लभन्ते। अनन्याश्चिन्तयन्तो मां ये जना पर्यपासते। तेषां नित्याभियुक्तानां योगक्षेमं महाम्यहम्।
ये प्यन्यते बता भक्त्या यजन्ते श्रद्धयान्विताः ते पिमामेव कौन्तेय्या यजन्त्यव्यते पूर्वकम् अहम् हि सर्वयज्ञानाम् भोक्ता च प्रभुरेव च न तु मामपि जानन्ते तत्त्वे नातश्च वन्तिते यान्ति देव प्रता देवान् पितृन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याचिनोपिमाम् पत्रम् पुष्पम् फलम् तोयम् यो मे भक्त्या प्रयच्छते तदहम् भक्त्युपहृतम् अस्नामि प्रयतात्मनः यत्करोऽसि यदस्नासि यज्जुहोऽसि ददासि यत् यत्तत्पश्यति कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवम् मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहम् सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु माम् भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः क्षिप्रम् भवति धर्मात्मा सस्वच्छान्तिम् निगच्छति कौन्तेय प्रतिजानेहि न मे भक्तः प्रणश्यते माम् हि पार्थव्यपाश्रित्य येऽपि स्युः पापयोनयः त्रियो वैश्यास्तथा शूद्रा तेऽपि यान्ति पराम् गतिम् किम् पुनर्ब्रह्मणा पुण्या भक्त्या राजर्षयस्तथा अनित्यम् सुखम् लोकम् इमम् प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजे माम् नमस्कुरु मामे वैश्यसि युक्त्वैव आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमो अध्यायः श्रीनारायणार्पणमस्तु हरेः ॐ। अथ विभूतियोग नामको दशमो अध्यायः आरभ्यते। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रेयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणाः प्रभवं न महर्षयः अहमादिर्हि देवानाम् महर्षीणाम् च सर्वशः यो मामजमनादिम् च वेत्ति लोकमहेश्वरम् असम्मूढसमर्त्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानम् सम्मोहः क्षमाम् सत्यम् दमः शमः सुखम् दुःखम् भवो भावो भयम् चाभयमेव च अहिंसा समता तुष्टिः तपोदानम् यशो यशः भवन्ति भावभूतानाम् मत्ता एव पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मदभावा मानसा जाता येषाम् लोका इमाः प्रजाः एताम् विभूतिम् योगम् च मम यो वेत्ति तत्त्वतः सो विकम्पेन योगेन युज्यते नात्र संशयः अहम् सर्वस्य प्रभवो मत्तः सर्वम् प्रवर्तते इति मत्वा भजन्ते माम् बुधा भावसमन्विताः मच्चित्तात् मद्गणप्राणा बोधयन्त परस्परम् कथयन्तश्च माम् नित्यम् तुष्यन्ति च रमन्ति च तेषाम् सततयुक्तानाम् भजताम् प्रीतिपूर्वकम् ददामि बुद्धियोगम् तम् येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजम् तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। अर्जुन उवाच परम् ब्रह्म परम् धामम् पवित्रम् परमम् भवान् पुरुषम् शाश्वतम् दिव्यम्
आदिदेवमजं विभुं आहुस्त्वा मृषयः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासः स्वयं चैव प्रवेशि मे सर्वमेतद्धृतं मन्ये यन्मां वदसि केशव नहि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमास्त्वं व्याप्य तिष्ठते कथं विद्यामहं योगिं त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन् मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यता कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् मरेचिर्मरुतामस्मि नक्षत्राणामहं शशे वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां वनश्चास्मि भूतानामस्मि भुवि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषु यक्ष रक्षसाम् वसूनां पावकश्चास्मि मेरुः शिखरिणामहम् पुरोदसां च मुख्यं मां विद्धि पार्थ बृहस्पतिम् सेनानीनामहं सन्द सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्म्येकमक्षरम् यानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थ सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथ सिद्धानां कपिलो मुनिः उच्चये स्रवसमस्वानां विद्धि मामृतोद्भवम् एरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रम् धेनूनामस्मि कामधोक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहम् पितॄणामर्यमा चास्मि यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहम् मृगाणां च मृगेन्द्रोऽहम् वैनतेयश्च पक्षिणां पवनः पवतामस्मि राम शस्त्रभृतामहम् जशाणां मकरश्चास्मि स्त्रोतसामस्मि जाह्नवे सर्गाणां मादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवदतामहम् अक्षराणां मकारोऽस्मि द्वन्द्वः सामास्तिकस्य च अहमेवाक्षय कालो धाताहं विश्वतो मुखः मृत्योः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिः श्रीर्वाक्च नारेणां स्मृतिर्मेधाधृतिक्षमा बृहत् सामत्तथा साम्नां गायत्रे छन्दसाम्नहम् मासानां मार्गशीर्षोऽहम् मृतूनां कुसुमाकरः द्योतं चलयतामस्मि तेजस्तेजस्विनामहम् जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम् वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कवेः दण्डो दमयतामस्मि नीतिरस्मि जगेशताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन
न तदस्ति विना यस्यान् मया भूतं चराचरम् नान्तोऽस्ति मम दिव्यानां विभूतेनां परन्तप एषतुद्देशत प्रोक्तो विभूतिर्विस्तरो मया यद्यद् विभूतिमत्सत्त्वम् श्रीमदूर्जितमेव वा तत्तद्देवापगच्छत्वम् मम तेजं ससम्भवम् अथवा बहुनेतेन किमज्ञातेन तवार्जुन विष्टभ्याहमिदं कृत्स्न एकांशेन स्थितो जगत् ओम तत्सदिते श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति योगो नाम दशमो अध्यायः श्रीनारायणार्पणमस्तु हरेः ओम ओम अथ विश्वरूप दर्शन योग नामको एकादशो अध्यायः प्रारभ्यते अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्म संजितं यद्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययो हि भूतानां श्रुतो विस्तरसो मया त्वत्ता कमलपत्राक्ष महात्म्यपेक्षाव्ययम् एवमेतद्यथार्थत्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थ रूपाणि शतशोथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतानि च पश्चादित्तान् वसून् रुद्रान् अश्विनो मरुतस्तथा बहून्यद्दृष्टपूर्वाणि पश्याश्चर्याणि भारत इह कष्टं जगत्कृत्स्नं पश्याद्य सचराचरम् मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसे न तु मां शक्यसे द्रष्टुम् नैनैव स्वच्चक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमेश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमेश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकादिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमालाम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् अनन्तम् विश्वतो मुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्थम् जगत्कृत्स्नम् प्रविभक्तमनेकधा अपश्य देवदेवस्य शरीरे पाण्डवस्तदा तथा स विस्मयमाविष्टो हृष्टरो मा धनञ्जयः प्रणम्य शिरसा देवम् कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमेषं कमलासनस्थ मृषेश्च सर्वानुरगांश्च दिव्यान् अनेकबाहोदरवक्त्रनेत्रम् पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्तं न मध्यं न पुनस्तवादिम् पश्यामि विश्वेश्वर विश्वरूप किरीटनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तम् पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानम् त्वमव्यय शाश्वत धर्मगुप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवेद्य मनन्तबाहुं शशिसूर्यनेत्रम्
पश्यामि त्वां दीप्तहुताशवक्त्रम् स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिव्योर्दमन्तरम् हे व्याप्तं त्वयेकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमेहि त्वां सुरसङ्घा विशन्ते केचिद् भेता प्राञ्जलयो गृह्णन्ते स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्घा स्तुवन्ति त्वां स्तुतिभि पुष्कलाभे रुद्रादित्या वसवो ये च साध्या विश्वेस्तिनो मरुतश्चोष्मपाश्च गन्धर्व यक्षासुर सिद्धसङ्घा वीक्षन्ते त्वां विस्मिताश्चैव स्वर्गे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहु बहुबाहुरूपादं बहुदरं बहुदष्ट्राकरालं दृष्ट्वा लोका प्रव्यथितास्तथाहं नभस्पृशं दीप्तमनेकवर्णं व्यत्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो दष्ट्राकरालानि च ते मुखानि दृष्ट्वैव काला नलसन्निभाने दिशो न जाने न लभे च शर्मा प्रसीद देवे स जगन्निवासा अमे च त्वां धृतराष्ट्रस्य पुत्रा सर्वे सहे वनिपाल सङ्घये भीष्मो द्रोणः सुतपुत्रस्तथासौ सहास्मदेयैरपियोदमुख्यै वक्त्राणि ते त्वरमाणा विशन्ति दष्ट्राकरालानि भयानकानि केचिद् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चोल्लितैरुत्तमाङ्गै यथा नदीनां बहवोऽम्बुवेगा समुद्रमेवाभिमुखा द्रवन्ते तथा तवा मे नरलोकवीरा विशन्ति वक्त्राण्यपि विज्ज्वलन्ते यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्ध वेगाः तथैव नाशाय विशन्ति लोका स्तवापि वक्त्राणि समृद्ध वेगाः लेलय्यसे ग्रसमानः समन्तात् लोकान् समग्रान् वदनिर्ज्वलद्भिः तेजोभिरापूर्य जगत् समग्रम् भासस्तवोग्रा प्रतपन्ति विष्णो आख्याहि मे को भवानुग्रह रूपो नमोस्तु ते देव वर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यम् न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे येव स्थिता प्रत्यनेकेषु योद्धा तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्षस्व राज्यं समृद्धम् मयैवैते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यां नपि योध वीरान् मया हतास्त्वं जहि मां व्यतिष्ठा युध्यस्व जेता शिरणे सपत्नान् सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटे नमस्कृत्वा भूय एवाह कृष्णं सगद्गतं भीतभीता प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकृत्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतान्य दिशो द्रवन्ते सर्वे नमस्यन्ति च सिद्धसङ्घाः कस्माच्च ते न मेर्महात्मन् गरीयसे ब्रह्मणोऽप्यातिकट्रे अनन्त देवे स जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणं त्वमस्य विश्वस्य परं निधानं वित्तासि विद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा वायुर्यमोऽग्निवरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्ते तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोऽसि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापे
यच्चावह सार्थमसत्कृतोऽस्ति विहारसय्यासनभोजनेषु एकोतवाप्यच्युत तत्समक्षम् तच्छामहे त्वामहमप्रमेयम् पितास्ति लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न त्वत्समुस्त्यभ्यधिककृतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायम् प्रसादयेत्त्वामहमेष मेद्यम् पितैव पुत्रस्य सखैव सख्युः प्रिय प्रियायार्हसि देव सोढुम् अदृष्ट पूर्वम् हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यतितम् मनो मे तदेव मे दर्शय देव रूपम् प्रसीद देवे स जगन्निवास किरीटिनम् गदिनम् चक्रहस्तम् इच्छामि त्वाम् द्रष्टुमहम् तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदम् रूपम् परम् दर्शितमात्मयोगात् तेजोमयम् विश्वमनन्तमाद्यम् यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञाभ्यनिर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवम् रूप शक्य अहम् त्रिलोके द्रष्टुम् त्वदन्येन कुरु प्रवीर मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपम् घोरमेत्रिम् ममेतम् व्यपेतभे प्रेतमना पुनस्त्वम् तदेव मे रूपमिदम् प्रपश्य सञ्जय उवाच इत्यर्जुनम् वासुदेवस्तथोक्त्या स्वकम् रूपम् दर्शयामास भूया आश्वासयामास च भेतमेनम् भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच द्विष्टेदम् मानुषम् रूपम् तव सौम्यम् जनार्दन इदानीमस्मि संवृत्त सचेता प्रकृतिम् गतः श्रीभगवानुवाच सुदुर्दर्शमिदम् रूपम् दृष्टवानस यन्मम देवा अप्यस्य रूपस्य नित्यम् दर्शनकाङ्क्षिणः नाहम् वेदैर्न तपसा न दानेन न चेज्यया शक्य एवम् विदो द्रष्टुम् दृष्टवानसि माम् यथा भक्त्या त्वनन्यया शक्य अहमेवम् विदोऽर्जुन ज्ञातुम् द्रष्टुम् च तत्त्वेन प्रवेष्टुम् च परन्तप मत्कर्म कृन्मत्परमो मदभक्त सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः समामेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशो अध्यायः श्रीनारायणार्पणमस्तु हरेः ॐ अथ भक्तियोग नामक द्वादशो अध्यायः आरभ्यते अर्जुन उवाच एवम् सतत युक्ता ये भक्तास्त्वम् पर्युपासते ये चाप्यक्षरमव्यक्तम् तेषाम् के योगवित्तमाः श्रीभगवानुवाच मय्यावेश्य मनो ये माम् नित्ययुक्ता उपासते श्रद्धया परयोपेता ते मे युक्ततमा मताः ये त्वक्षरम निर्देश्यम् अव्यक्तम् पर्युपासते सर्वत्र गमचिन्त्यम् च कूटस्थमचलम् ध्रुवम् सन्नियम्येन्द्रियग्रामम् सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येनैव योगेन माम् ध्यायन्त उपासते तेषामहम् समुद्धरता मृत्युसंसारसागरात् भवामि न चरित्पार्थ मय्यावेशितचेतसाम् मय्येव मन आधत्स्व मयि बुद्धिम् निवेशय निवसिष्यसि मय्येव
अत ऊर्ध्वं न संशयः अत चित्तं समाधातुं न शक्नोसि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जयः अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथेदतप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्म फलत्यागम् ततः कुरुयतात्मवान् श्रेयो हि ज्ञानमभ्यासान् ज्ञानाध्यानम् विशिष्यते ध्यानात् कर्म फलत्यागात् त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानाम् मैत्रः करुण एव च निर्ममो निरहङ्कारः सम दुःखः सुखक्षमिः संतुष्ट सततम् योगे यतात्मा दृढ़ निश्चय मय्यर्पित मनो बुद्धि यो मत भक्त समे प्रिय यस्मान्नोद्विजते लोको लोकान्नोद्विजते च यः हर्षामर्ष भयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षा सुचिरदक्ष उदासेनो गतव्यतः सर्वारम्भ परित्यागे यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टे न शोचति न कांक्षते शुभाशुभ परित्यागे भक्तिमान्यः स मे प्रियः समः शत्रौ च मित्रे च तथा मानापमानयौ स्थितोष्णः सुख दुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौने संतुष्टो येन केनचित् अनिकेत स्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदम् यथोक्तम् पर्युपासते सदधानाम् मत्परमाम् भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशो अध्यायः श्रीनारायणार्पणमस्तु हरिः ॐ। अथ क्षेत्र क्षेत्रज्ञ विभाग योग नामको त्रयोदशोऽध्यायः आरभ्यते। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यपि दीयते एतद्यो वेत्ति तं प्राहो क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञं चापि मां विद्धे सर्वक्षेत्रेषु भारत क्षेत्र क्षेत्रज्ञयोर्ज्ञानम् यद्यज्ञानम् मतम् मम तच्छेत्रम् यच्च यादृक् च यद्विकारे यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितै महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकम् च पञ्चचेन्द्रियगोचराः इच्छा द्वेष सुखम् दुःखम् सङ्घातश्चेतनाधृतिः एतच्छेत्रम् समासेन सविकारमुदाहृतम् अमानित्वमदम्भित्वम् अहिंसाम् शान्तिरार्जवम् आचार्योपासनम् शौचम् स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् मनहङ्कार एव च जन्म मृत्युजराव्याधे दुःख दोषानुदर्शनम् असक्तिरत्नभिस्वङ्ग पुत्रदार गृहादिशो नित्यम् च समचित्तत्व मिष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणे विविक्तदेशसेवित्वम् मरतिर्जनसंसदे अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानम् यदतोऽन्यथा ज्ञेयम् यत्तत्प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परम् ब्रह्म न सत्तन्नासदुच्यते
सर्वतः पाणिपादं तत् सर्वतोक्षिशिरो मुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठते सर्वेन्द्रिय गुणाभासं सर्वेन्द्रिय विवर्जितं असक्तं सर्वभृत्यैव निर्गुणं गुणभोक्तृच बहिरन्तश्च भूतानां अचरं चरमेव च सूक्ष्मत्वात् तत् विज्ञेयं दूरस्थं चान्तरिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृच्च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मदभक्ता एतत् विज्ञाय मदभावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादे उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसंभवान् कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ते केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवम् अजानन्त श्रुत्वा निभ्य उपासते तेऽपि चाति तरन्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञ संयोगात् तद्विद्धे भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्वविनश्यन्तं य पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमेश्वरं न हि न्यस्तात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थमनुपश्यते तत एव च विस्तारम् ब्रह्म सम्पद्यते तथा अनादित्वा निर्गुणत्वात् परमात्माव्यमव्यय शरीरस्थोऽपि कौन्तेय्य न करोति न लिप्यते यथा सर्वगतम् सौक्ष्म्या दाकाशम् नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नम् लोकमिमम् रविः क्षेत्रम् क्षेत्रे तथा कृत्स्नम् प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरम् ज्ञानचक्षुषा भूतप्रकृतिमोक्षम् च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः श्रीनारायणार्पणमस्तु हरेः ॐ ॐ अथ गुणत्रय विभाग योग नामको चतुर्दशो अध्यायः प्रारभ्यते श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहम् सम्भव सर्वभूतानां ततो भवति भारत
सर्वयोनिस्कौन्तेय मूर्तय संभवन्त्याह तासां ब्रह्म महद्योनिं रहं बीजप्रदः पिता सत्वं रजस्तम इति गुण प्रकृति संभवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकामनामयम् सुखसंगेन बध्नाते ज्ञानसंगेन च नघ रजो रागात्मकं विद्धे कृष्णासंगसमुद्भवम् तन्निबध्नाते कौन्तेय कर्म संगेन देहिनम् तमस्त्वज्ञानजं विद्धे मोहनं सर्वदेहिनाम् प्रमादालस्य निद्रार्हे तन्निबध्नाति भारत सत्वं सुखे संजयते रज कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्यत रजस्तमश्चाभिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भ कर्मणामशमः स्पृहा राजस्येतानि जायन्ते विवृद्धे भरतर्षभा अप्रकाशोपवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे गुरुनन्दन यदा सत्त्वे प्रवृद्धे तो प्रलयं याति देहभृत् तदोत्तमविदां लोकान् नमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गे सुजायते तथा प्रलयेन तस्तमसे मूढयो निसुजायते कर्मणः सुकृतस्याभो सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वा सञ्जायते ज्ञानम् रजसो लोभ एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टा न पश्यते गुणेभ्यश्च परं वेत्ते मद्भावं सोऽति गच्छते गुणानेतानतित्यत् त्रिन्देहि देह समुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्ते मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रिन् गुणानेतान् न ते तो भवति प्रभो किमाचार कथं चेता स्त्रीगुणानति वर्धते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टे संप्रवृत्तानि न निवृत्तानि काङ्क्षते उदासेन वदासेनो गुणैर्यो न विचल्यते गुणा वर्तन्त इत्येव यो वतिष्ठति निङ्गते समदुःख सुख स्वस्थ समलोष्टास्म काञ्चन तुल्य प्रिया प्रियोधेर तुल्य निन्दात्म संस्तुतिः मानापमानयोस्तुल्य तुल्यो मित्रारिपक्षयोः सर्वारम्भ परित्यागे गुणातीतस्य उच्यते मां च योग्यविचारेण भक्तियोगेन सेवते सगुणान् समतीत्येतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशो अध्यायः श्रीनारायणार्पणमस्तु हरेः ॐ अथ पुरुषोत्तम योग नामको पञ्चदशो अध्यायः प्रारभ्यते
श्री भगवानुवाच उर्वमूलमधशाखम् अश्वत्थम् प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तम् वेद स वेदवेत् अधश्चोर्वम् प्रसृतास्तस्य शाखा गुणा प्रवृद्धा विषय प्रबालाः अधश्च मूलान्यनुसन्तनानि कर्मानुबन्धेनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनम् स्वविरोढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदम् तत्परिमार्गितव्यम् यस्मिन् गताना निवर्तन्ते भूयः तमेव चाद्यम् पुरुषम् प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणे निर्माणमोहाजित सङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुख दुःख सञ्ज्ञैर्गच्छन्त्यमूढा पदमव्ययम् तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमम् मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानिन्द्रियाणि प्रकृतिस्थानिकर्षते शरीरम् यदवाप्नोते यज्जाप्युत्क्रामतेश्वरः गृहेत्वैतानि संयाते वायुर्गन्धानि वाशयात् श्रोत्रम् चक्षुस्पर्शनम् च रसनम् घ्राणमेव च अदेष्टाय मनश्चायम् विषयानुपसेवते उत्क्रामन्तम् स्थितम् वापि भुञ्जानम् वा गुणान्वितम् विमूढानानुपश्यन्ते पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनम् पश्यन्त्यात्मन्यवस्थितम् यततोऽप्यकृतात्मानो नैनम् पश्यन्त्यचेतसः यदादित्यगतम् तेजो जगद्भासयतेऽखिलम् यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्धि मामकम् गामाभिश्च च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधे सर्वा सोमो भूत्वा रसात्मकः अहम् वैश्वानरो भूत्वा प्राणिनाम् देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नम् चतुर्विधम् सर्वस्य चाहम् हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनम् च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् त्वा विमो पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कोटस्तुक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदारितः यो लोकत्रयमाविश्य विभर्त्यव्यय ईश्वरः यस्माच्छरमतेतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे प्रथिता पुरुषोत्तम यो मामेव सम्मूढो जानाति पुरुषोत्तमम् स सर्वविद् भजते माम् सर्वभावेन भारत इति गुह्यतमम् शास्त्रम् इदमुक्तम् मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः श्रीनारायणार्पणमस्तु हरिः ॐ दैवासुरसम्पद्विभागयोगनामको षोडशोऽध्यायः आरभ्यते श्रीभगवानुवाच अवयम् सत्त्वसंशुद्धे ज्ञानम् योगव्यवस्थितिः दानम् दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोध त्यागः शान्तिरपेशुनम् दया भूतिस्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम् तेज क्षमा धृते शौचम् अद्रोहो नातिमान्यता भवन्ति सम्पदम् दैवीम् अविजातस्य भारत
दंभो दर्पोभिमानश्च क्रोधः पारस्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं देवे सम्पद्विमोक्षाय निबन्धाय सुरे मता मासु च सम्पदं देवीं अभिजातोऽसि पाण्डव द्वाभूत सर्गो लोकेऽस्मिन् देव आसुर एव च देवो विस्तरश प्रोक्ता आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनानापि दुरासुराः न शौचं नापि चाचारौ न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनिश्वरम् अपरस्पर सम्भूतम् किमन्यत् कामहेतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माण छयाय जगतो हिता काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयाञ्च त्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशसतैर्बद्धा कामक्रोधपरायणाः एहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्यसि मनोरथम् इदमस्तेदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रु हनिस्ते चापरान्नपि ईश्वरोऽहमहं भोगे सिद्धोऽहं बलवान् सुखे आड्यो वेज्जनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिश्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञेस्ते दम्भे नाविधिपूर्वकम् अहङ्कारं बलं दर्पम् कामं क्रोधं च संश्रिताः मात्मात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमशुभान् नासुरेष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मने मामप्राप्येव कौन्तेय्य ततो यन्त्यदमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभ तस्माद्देतत्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय्य तमुद्वारस्त्रिभिर्नरः आचार्यत्यात्मनः श्रेय ततो याति परां गतिं यः शास्त्रविधिमुत्तृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसे ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशो अध्यायः श्रीनारायणार्पणमस्तु हरेः ॐ। अत श्रद्धात्रय विभाग योग नामको सप्तदशोऽध्यायः आरभ्यते। अर्जुन उवाच ये शास्त्रविधिमुत्तृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहोरजस्तमः। श्रीभगवानुवाच त्रिविधा भवते श्रद्धा देहिनां सस्वभावजा सात्विके राजसे चैव तामसे चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धा स एव सः।
यजन्ते सात्विका देवान् यच्छ रक्षांसि राजसाः प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कार संयुक्ताः कामराग बलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानम् तेषां भेदमिमं शृणु आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहारः सात्विकप्रियाः कट्वं लल्लवणात्युष्ण तीक्ष्णरुक्षविदाहिनः आहारा राजसस्येष्टा दुःखशोकामयप्रदाः यातयाबं गतरसं पोतिपर्युषितं च यत् उच्छिष्टमपि चामिथ्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विदृष्टो य इज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धायत फलम् दम्भार्थमपि चैव यत् इज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं विदहेनम सृष्टान्नं मन्त्रहेनम दक्षिणम् श्रद्धाभिरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरु प्राज्ञ पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रह भावसंशुद्धिरित्येतत् तपो मानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपो दम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवं मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तवम समुदाहृतम् दातव्यमित यद्दानम् दीयते नुपकारिणे देशे काले च पात्रे च तद्दानम् सात्विकम् स्मृतम् यत्तु प्रत्युपकारार्थम् फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टम् तद्दानम् राजसं स्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातम् तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविदः स्मृतः ब्रह्मणस्तेन वेदाश्च यज्ञाश्च विहितः पुरा तस्मादोमित्युदाहृत्य यज्ञदानत्तपः क्रियाः प्रवर्तन्ते विधानोक्ता सततम् ब्रह्मवादिनाम् तदित्यनभिसन्धाय फलम् यज्ञतपः क्रिया दानक्रियाश्च त्रिविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे सातुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदति चोच्यते कर्म चैव तदर्थेयम् सदित्येवाभिधीयते अश्रद्धया हुतम् दत्तम् तपस्तप्तम् कृतम् च यत् असदित्युच्यते पार्थ न च तत्प्रीत्यनो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः श्रीनारायणार्पणमस्तु हरिः ॐ। अथ मोक्षसन्न्यासयोगनामको अष्टादशोऽध्यायः आरभ्यते। अर्जुन उवाच
सन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागस्य च ऋषिकेश पृथक् केशिनिषोदनम् श्रीभगवानुवाच काम्यानां कर्मणां न्यासम् सन्यासं कवयो विदुः सर्वकर्म फलत्यागम् प्राहुस्त्यागम् विचक्षणाः त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदान तपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरत सत्तम त्यागो हे पुरुष व्याघ्र त्रिविध संप्रकीर्तितः यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि संगम त्यक्त्वा फलानि च कर्तव्यानि ते मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु सन्न्यास कर्मणो नोपपद्यते मोहात्तस्य परित्याग तामस परकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात्यजेत् सकृत्वा राजसं त्यागम् नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन संगं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्ट्यः कुशलं कर्म कुशलेनानुसज्जते त्यागे सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्मण्यशेषतः यस्तु कर्म फलत्यागे सत्यागित्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलम् भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चेतानि महाबाहो कारणानि निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धे सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक् चेष्टा दैवं चैवत्र पञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारं मात्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वान् न स पश्यति दुर्मते यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमा लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविध कर्म चोदना कर्णं कर्म कर्ते ते त्रिविध कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्याने यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमिक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्यसात्विकम् पृथक्त्वेन तु यज्ञानं नानाभावन् पृथग्विधान् वेद्य सर्वेषु भूतेषु तज्ज्ञानं विद्धिराजसं यत्तु कृष्णवदेकस्मिन् कार्ये सत्तमहेतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतं नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष च पौरुषम् मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो नहं वादे धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागे कर्म फल प्रेप्सु लब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परकीर्तितः अयोक्तः प्राकृतः स्तब्धः षठो नैष्कृतिकोल्लसः विषादे दीर्घसूत्रे च कर्ता तामस उच्यते बुद्धिर्भेदं धृतिश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथकत्वेन धनञ्जय
प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ते बुद्धिस्सा पार्थ सात्त्विके यया धर्मम अधर्मम च कार्यम चाकार्यमेव च अयथावत् प्रजानाते बुद्धिस्सा पार्थ राजसे अधर्मं धर्ममिति या मन्यते तमसा वृता सर्वार्थान् विपरीतांश्च बुद्धिस्सा पार्थ तामसे धृत्या यया धारयते मनः प्राणेन्द्रिय क्रिया योगेनाभ्यभिचारिण्या धृतिः सापार्थ सात्त्विके यया तो धर्म कामान् तान् धृत्या धारयतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षे धृतिः सापार्थ राजसे यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चन्ति दुर्मेधा धृतिः सापार्थ तामसे सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुखान्तं च निगच्छते यत्तदग्रे विषमिव परिणामे वृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धे प्रसादजम् विषयेन्द्रिय संयोगात् यत्तदग्रे मृतोपमम् परिणामे विषमिव तत्सुखं राजसं स्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थम् तत्तामसमुदाहृतम् न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः समोदमस्तपः शौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजम् शौर्यं तेजो धृतिं दाक्ष्यं युद्धे चाप्यपलायनम् दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम् कृषिगोरक्षवाणिज्यं वैश्य कर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्म निरतः सिद्धिं यथा विन्दति तच्छृणो यतः प्रवृत्ति भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयां स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वभावा नियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय्य सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृता असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः निष्कर्म्य सिद्धिं परमां सन्न्यासेनाधिगच्छते सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोत् निबोध मे समासेनैव कौन्तेय्य निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्ध्या युक्तो धृत्यात्मानं नियम्य च शब्दादिन् विषयान् त्यक्त्वा रागद्वेषोऽभ्युदस्य च विवेक्तस्ते वेलग्वासे यतवाक्काय मानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारबलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्म भूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षते समः सर्वेषु भूतेषु मद्भक्तिं लभते परम् भक्त्या मामभिजानाते यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम् सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोते शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वमहङ्कारान् न श्रोष्यसि विनङ्क्षसि यदहङ्कारमाश्रित्य न चोच्य इति मन्यसे मिथ्ये स्वव्यवसायस्ते
प्रकृतिस्त्वान्नियोक्षते स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुम् नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वर सर्वभूतानाम् हृद्देशेऽर्जुन तिष्ठते भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातम् गुह्यात्तरम् मया विमृश्ये तद्दशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमम् भूय शृणु मे परमम् वचः इष्टोऽसि मे दृष्टमिति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्व्याचे माम् नमस्कुरो मामेवेश्यसि सत्यम् ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकम् शरणम् व्रज अहम् त्वाम् सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदम् ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यम् न च माम् योऽभ्यसूयते य इमम् परमम् गुह्यम् मद्भक्तिस्त्व विधास्यते भक्तिम् महि पराम् कृत्वा माम् मे वैश्यस्य संशयः न च तस्मान् मनुश्चेसु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवे अध्येष्यते च य इमम् धर्म्यम् संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावानम् सूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेतच्छ्रुतम् पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोह प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोह स्मृतिर्लब्ध्वा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनम् तव सञ्जय उवाच इत्यहम् वासुदेवस्य पार्थस्य च महात्मनः संवादमिमम् श्रोसम् अद्भुतम् रोमहर्षणम् व्यासप्रसादात् श्रुतवान् एतद्गुह्यमहम् परम् योगम् योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयम् राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयो पुण्यम् हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतम् हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नेतिर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवत् गीतासूपनिषत्सु ब्रह्म विद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसन्न्यासयोगो नाम अष्टादशोऽध्यायः श्रीनारायणार्पणमस्तु हरेः ॐ तत्सत् हरेः ॐ तत्सत् हरेः ॐ तत्सदिति